हरे कृष्णा अर्जुन उवाच किम नाम सहस्राणी जपते च पुनः पुनः यानि यानी ना दिव्याच केशव श्रीभगवान् उवाच मत्स्यं कूर्मं वराहं च वामनं च जनार्दनम् गोविन्दं पुण्डरीकाक्षम् माधवं मधुसूदनम् पद्मनाभं सहस्राक्षम् वनमालिं हलायुधं गोवर्धनं हृषिकेशम् वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गम् गरुडध्वजम् अनन्तं कृष्णगोपालम् जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणाम् फलम प्राप्तनोति मानवः अमायाम् वा पौर्णमास्याम् एकादश्यां तथैव च संध्याकाले स्मरेत् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपेत् नित्यं सर्वपापैः प्रमुच्यते इति श्रीकृष्ण अर्जुनसंवादे श्रीविष्णोर् सम्पूर्णम्